सप्रजागरः ऊर्ध्वगस्सत्पथाचार प्राणदप्रणवपनः प्रमाणं प्राणनिलय प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्ममृत्युजरातिगः भूर्भुवस्वस्तरुस्तारस्सपिता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नादेव च आत्मयोनि स्वयं जातो वैखानसामगायनः देवकी नन्दनस्रष्टक्षितिशपापनाशनः शङ्खभृन्नन्दकी चक्री शाङ्गधन्वा गदाधरः वृतङ्गपाणिरक्षोभ्यः सर्वप्रहनरायुधः ॐ नमो भगवते वासुदेवाय इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितम् य इदं शृणुयान्नित्य यश्चापि परिकीर्तयेत् नाशुभं नापि यत्किञ्चित् सोमुत्रेह च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् ऐशो धनसमृद्धः स्यात् क्षुद्रसुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममथार्थी चार्थमवाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाः भक्तिमान् यः सदोथाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलं श्रियमाप्नोति श्रेयप्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगाद् बन्धो मुच्यते बन्धनात् भयान्मुच्यते भीतस्तु मुचेतापन्न आपदः दुर्गान्यतितरत्याशु पुरुषपुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्तवमधीयान श्रद्धा भक्ति समन्वितः युज्येतात्मा सुख क्षान्ति श्रीधृति स्मृति कीर्तिभिः न क्रोधं न च मात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौसचन्द्रार्कनक्षत्रखण्डिशो भूर्महो दधिः वासुदेवस्य वीर्येण विदृता निमनात्मनः ससुरासुरगन्धर्वं सयक्षो रजराक्षसम् जगद्वशे वर्तते दं कृष्णस्य सचराचरं
इंद्रियानि मनो बुद्धि सत्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञैव च सर्वागमानामाचार प्रथमं परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरचितः विषया पितरो देव महाभूतानि धातवः जंगमा जंगमं भेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्या शिल्पादि कर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् पथेद्यैच्छेत् पुरुषा श्रेयप्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययम् भजन्ति ये पुष्कराक्षं नते यान्ति पराभवम् ॐ नमो भगवते वासुदेवाय Thousand names of Vishnu. So, anybody have any questions? Shadows. Had the mute button in? I was playing a previous recording. Oops. Was the sound out during the whole Vishnu Sahasranam? No, just for now. Oh. Okay. Where was I? Chastising. Why don't you have any questions? We just talked about some really abstruse stuff. Things that could completely derail devotees' service and have
derailed many devotees' service. And you don't have any questions? Nobody has any questions? Hare Krishna. Get sound? Okay. So the best way to overcome all these anarthas is simply to chant? Is this the most effective thing? You're chanting, but what are you doing when you're chanting? You're chanting, what are you desiring when you're chanting? Remember we told the story of the desire tree. Huh? The traveler is walking through the forest and he's very tired and hungry and thirsty, and then he comes to this tree